ॐ श्रीमात्रे नमः नमः स्त्रियै लोकदात्र्यै ब्रह्ममात्रे नमो नमः नमस्ते पद्मनेत्रायै पद्ममुख्यै नमो नमः प्रसन्नमुखपद्मायै पद्मकान्त्यै नमो नमः नमो बिल्बवनस्ताय विष्णुपत्यै नमो नमः विचित्रक्षामधारिण्यै पृदुश्रोण्यै नमो नमः पक्वबिल्वाफलापीना तुङ्गसैन्यै नमो नमः सुरक्तपद्मपत्राभा करपादतले शुभे सुरत्नाङ्गदकेयूरा काञ्चीनूपुरशोभिते यक्षकर्दमसंलिप्ता सर्वाङ्गे कटकोज्वले माङ्गल्याभरणैश्चित्र्यै मुक्ता हरैर्विभूषिते ताटङ्कैरवतंसैश्च शोभमानामुकाम्बुजे पद्महस्ते नमस्तुभ्यं प्रसीदा हरिवल्लभे ऋग्यजुस्सामरूपायै विद्यायै ते, ते नमो न प्रसीदास्मान् कृपा दृष्टि पातैरालोकयिब्धिजे ये दृष्टा ते त्वया ब्रह्मा रुद्रेन्द्रत्वं समुप्नुयुः इति स्तुता तदा देवै विष्णुवक्षस्तलालया विष्णुना सह सन्दृश्या रमा प्रीतावधुः सुरान् सुरारिन् सह साहत्वा स्वपधानि गमिष्यतः ये स्थानहीन स्वस्थाना स्वस्ताना द्रंशिता येन राभुवि ते मामनेन स्तोत्रेण स्तुत्वा स्थानमवाप्नुयुः ॐ श्रीमहालक्ष्मी